ओम श्री परमात्मने नमः। अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणि भगवती अष्टादशाध्यायिनी अम्ब त्वामनुसन्ततामि भगवद्गीते भवद्वेषिणि नमोऽस्तु देव्यास विशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो नानमय प्रदीपक प्रबन्न पारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंससानूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं। भीष्मद्रोणतडा जयद्रथचला कान्तारणीलोत्पला शल्यग्राहवती कृपेण भगिनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोरमकर दुर्योधनावर्तिनी सोतीर्ण खलु पाण्डवैरणनदी कैवर्तक केशवः पाराशर्यवस सरोजममलम् पाराशर्यवसरोजममलं कीदातकन्दोत्कडं नानाख्यानकेशरं हरिकथा सम्बोधनाबोधितं लोके चच्चन षट्पदिरगरगग बेबीयमान मुदा मुदा भूया भूयाद् भारत भंगजं कलिमल प्रध्वंसिन श्रेयसे मूगं करोति वाचालं पंगुल्लंघयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम्। गीता शास्त्रमिदं पुण्यं यः पठेत् प्रियतः पुमान् विष्णो पद्मवाप्नोति भयलु शोकादिवर्जितः। गीताध्ययन शीलस्य प्राणायाम परस्य च नैव सन्ति पापानि पूर्वजन्म कृतानि च मलनिर्मोसनं पुंसां चलस्नानं दिने दिने शकृत्कीदाम्बसि स्नानं संसारमलनाशनम्। गीता सुखिता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुख भस्मात् विनिसृता भारता स्मृत सर्वस्वं विष्णोर्भक्त्रात् विनिसृतम्। गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावक तोक्ता गोपालनन्दनक पार्थो वच्च सुधीर्भोक्त दुःखदं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माभ्येगन्तस्य देवस्य सेवा
शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयने योगी भृत्यानगम्यं वन्दे विष्णुं भवभयकरं सर्वलोकैकनाथं यं ब्रह्म वरुणेन्द्र रुद्र रुद्रमरुदग स्तुन्वन्ते दिव्यस्तवैः वेदे साङ्गपदक्रमोपनिषदैः गायन्ति यं सामकाः ध्यानावस्थिततट्कतेन मनसा पश्यन्ति यै योगिनः पश्यान्तं नदु विदुसुरासुरगणाः देवाय तस्मै नमः इति गीता ध्यानं सम्पूर्णम्। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत संजय उवाच दृष्ट्वा पाण्डवा नीकं यूढन् दुर्योधन नस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमगधेन च मुं व्यूढान् तिरुपतपुत्रेण तव शिष्येन धीमता अत्र शूरमहेश्वासाः भीमा अर्जुन समायुधि युयुधानो विराटश्च तिरुपतश्च मकारथः धृष्टकेतुसेकितानक काशीराजस्य वीर्यवान् पुरजित् कुन्दिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौषा च वीर्यवान् सौभद्रो द्रुपदेयाश्च सर्व एव मकारताः अस्माकं विशिष्टाये तानि बोधात् विजोतमा नायक मम सैन्यस्य चञ्चनातन् तान् ब्रवीमिते भवान् भीष्मश्च कर्णश्च किरुबश्च समितिञ्जयः अश्वत्थाम विकर्णश्च सौमदत्तिस्तदैव च अन्ये च बहवः शूराः मदते त्यक्तजीविताः नानाशस्त्रप्रकरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं विदमे दीक्षां फलं भीमाभिरक्षितम् अयनेषु सर्वेषु यथा भागमवस्थिताः भीष्ममवोभिरक्ष भीष्ममेवाभिरक्षन्त् भवन्तः सर्व एव हि दस्य सञ्जनयन् हर्षन् गुरुवीर्तपितामहः सिंहनादन् विनित्योचैः चङ्गन् तत्मौ प्रतापवान् तदा संगाच पेर्यच्च पणवानक गोमुखाः सखा सैवाप्य अन्यन्त ससाब्दस्तु मुलो भवत् तदा स्वेदै अयर्युक्ते मगधे स्यन्तने स्थितौ माधव पाण्डवश्चैव दिव्यौ संगौ प्रदत्मनुः पाञ्चजन्यं कृषिकेशः देवदत्तं धनञ्जयः पौण्ड्रन् धत्मौ स्मगा संगं भीमकर्म मृगोदरः
अनंत विजयं राजा कुन्ती पुत्रो युधिष्ठिरः नकुलः सहदेवश्च शुको च मणिपुष्पकौ कास्यश्च परमेश्वासः शिखण्डी स महारथः धृष्टद्युम्नो विराडश्च सात्यकिशापराजितः तिरुपते याश्च पृथिवीपदे पौभद्रश्च महाभागुः संगाण्डात्मु पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो वियनुनादयन् अतौ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंवादे धनुरुद्यम्य पाण्डवः गिरिशिकेशन् तदा वाक्यम् इदमागमहीपदे अर्जुनोवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुं कामानवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेशेकं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियसीकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां समहीषिताम् उवास पार्थ पश्यैतान् समवेदान् कुरुनिति तत्र पश्य स्थितान् पार्थः पितॄनता पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुकृतश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेयः सर्वान् बन्धूनवस्थिता कृपया परयाविष्टः विसितन्निदमब्रवीत् अर्जुनोवाच तिष्ठेवं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेबतुश्च शरीरे मे रोम हर्षश्च जायते काण्डीवं श्रं सदे अस्तात् इत्वक्षैव परिदक्ष्यते न च शक्नोम्यसंस्थातुं भ्रमतीव च मे मनः निमितानि तपस्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि अथवा स्वजनमागवे नाकाङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगे जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा तानि च आचार्य पितरौ पुत्राः तथैव पितामहाः मातुला स्वसुरा पौत्राः श्याला सम्बन्धेनस्तथा
एतान्न अंधुमिच्छामि इग्नर्दोऽपि मधुसूदन अभित्रैलोक्य राज्यस्य एतो किन्नु मखीकृते निगत्यथातराष्ट्रान्नक काप्रीति स्यात् जनार्दन पापमेव श्रये तस्मान् अद्वैतानादतायिनः तस्मान्नार्क वयं मन्तुं धातराष्ट्रान् स्वभान् तवान् स्वजनन्की कथं मत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभो भगत शेषक कुलक्ष्य कृतं दोषं मित्रोके च पातकं कथन्न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्ष्य कृतं दोषं प्रपश्यद्वि जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्म सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रतिष्यन्ति कुलस्त्रियः स्त्रीषु तुष्टासु वाष्णेय जायते वर्णसङ्करः सङ्करोत्नरकायैव कुलज्ञानं कुलस्य च वदन्ति पितरोऽप्य येषां लुप्तपिण्डोदक्रियाः दोषैरेदै कुलज्ञानां वर्णसङ्करकारकैः उच्चान्यन्ते जातिकर्माः कुलधर्म सशाश्वताः उच्चन्न कुलधर्माणां मनुष्याणां सनातन नरके नियतौ वासः भवतीत्यनुशुश्रुमा अगो बद मगद्भावं कर्तुव्यवसिता वयं यत्राज्य सुखलोभेन अन्धुं स्वजनमुद्यताः यदि मामप्रतीकारम् असस्त्रं शस्त्रपाणयक धातराष्ट्ररणे अन्युः तन्मे क्षेममदं भवेत् संजयुवाच एवमुक्त्वा अर्जुन संख्ये रथोपस्थ उपाविशत् विसृज्य स्मर्जन् शापं शोकसंविघ्ननामसक ओं दक्षदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्य योगः। संजय उवाच तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैप्यं मास्मगमपार्थ नैदत्त्वय्युपपद्यते शूद्रं हृदयं दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुनोवाच कथं भीष्मकं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्कावरिसूदन गुरु नगत्वा हि महानुभावान् श्रेयो भोक्तुं पैच्यं बीजलोके अत्वार्थकामां तु गुरुनिकैव पुञ्जीय भोगान् रुधिरप्रदिग्धान् न चेतद्विद्मः करीयक यद्वा जयेम यदि वा नो जयेयुः यानेव अत्वा न जिजीविषामः देवस्थिता प्रमुखे धार्तराष्ट्राः
कार्पण्यतोष भगतस्वभावः पृच्छामि त्वान् धर्म सम्मूढ सेताक यच्छ्रेयस्या निश्चितं ब्रूहि तन्मे शिष्यस्तेकं जाधि मां त्वां प्रपन्नं न हि प्रपश्यामि मम पणुत्यात् यच्छोगमुच्छोषणमिन्द्रियाणाम् अवाप्य वसपत्नमृद्धं राज्यं सुराणामपि छाद्धि भत्यं संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तपः न योज्य इति गोविन्दं भोक्त्वा दूष्णीं बभूवः तमुवास ऋषिकेशः प्रकाश सन्निव भारत सेनयोरुभयोर्मध्ये विसीदन्तमिदौ वसक श्री भगवानुवाच असोच्यानन्व शोषन् सस्त्वं प्रज्ञावादां स्पाशसे कदा सूंस नानुशोषन्ति पण्डिताः न त्वेवागञ्चातुनासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारै यौवनञ्जरा तथा देहोन्द्र प्राप्तिः धीरस्तत्र न मुह्यते मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्याः स्थांस्ति तितिक्षस्व भारत यं यदयन्त्येते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सौमृत्यवाय कल्पते नासदो विद्यते भावः नाभावो विद्यते सदक उभयोरपि दृष्टोऽन्तः इद्वनयो तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः न अनासिनो प्रमेयस्य तस्मात् युध्यस्व भारत येनौ वेत्ति अन्धारं यस्यैनं मन्यते अतम् उभौ तौ न विजानीतः कायं मन्दिन अन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भवित्रवा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते अन्यमाने शरीरे वेदा विनाशिनं नित्यं भयेन मजमौययं कथं स पुरुषः पार्थ घातयति अन्धकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान् यन्यानि संयाति नवानि देहे नैनं चिन्तन्ति
शस्त्राणि नैनन्दगति भावगः न चैनङ्गु क्लेदयन् यन्त्यापक न शोषयति मारुतक अच्छेत्योय मदाख्योऽयम् अक्लेत्यो शोष्य एव च नित्यः सर्वकतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकायोऽयमुच्यते तस्मादेवं विदित्वैनं नानु शोषितुमर्हसि अथ चैनन् नित्यजातं नित्यौ वा मन्यसे मृतं तथापि त्वं महाभागो नैवं शोषितुमर्हसि चादस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधानान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तदैव कान्यक आश्चर्यवच्चै नमः शृणोति श्रुत्वाप्येनौ वेदन चैव कच्चित् देहि नित्यमभक्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं योषितुमर्हसि स्वधर्ममपि सावेक्ष्य नविकम्पितुमर्हसि धर्म्याद्धि युद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते यदृच्छया सोपपन्नं स्वकर्तवारमपवृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ से त्वं विमन् धर्म्यं सङ्ग्रामन्न करिष्यसि ततस्त्वधर्मं कीर्तिं च सिद्ध्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देव्ययां संभावितस्य साकीर्तिके मरणादतृच्यते भयात्रणादु परतं मंस्यन्ते त्वां मगारथाः येषां च सत्त्वं बहुमतः भूत्वा याक्षसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाकिताः निन्दन्तस्तव सामाथ्यं ततो दुःखतरन्तु किम् अदो वा प्राप्स्यसि स्वर्गं स्थित्वा वा भोक्ष्यसि महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभालाभौ जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि याशादेऽपि गता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रकाश्यसि नेकाभिक्रममाको नाशोस्ति वायो न विद्यते स्वल्पमभ्यस्वधर्मस्य त्रायते मगतो भयात् व्यवसायात्मिका बुद्धिः रेकेक कुरु नन्दन बहु शाखाख्यनन्दाश्च
बुद्धयो व्यवसायिनां यामिमां पुष्पिता वाचं प्रवदन्ति यव विवशितक वेदवादरदा पार्थ नान्यतस्तीतिवातिनक कामात्मान स्वर्गपराग जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगे भोगैश्वर्य प्रसक्तानां तया पकृतसेत्तसां व्यवसायात्मिक बुद्धिः समादौ न विधीयते त्रैगुण्य विषया वेदाग निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संपुलुतोतके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धयो समो भूत्वा समत्वै योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जगादीग उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ताये फलं त्यक्त्वा मनीषिणः जन्म बन्धविनिर्मुक्ताः पदं गच्छन्यनामयम् यदा देवोगकलिकं बुद्धिर्वियति दर्श्यते तदा खन्दासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्नादे युधास्तास्यति निश्चला समाधा वचल बुद्धिः तथा योगमवाप्यसे अर्जुन उवाच स्थित प्रज्ञस्य का भासा समाधिस्तस्य केशव स्थितिधि किं प्रभावेशत किमासीतौ व्रजेत किं श्रे भगवानुवाच प्रजाघाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनो तुष्टः स्थितप्रज्ञस्तोच्यते दुःखे स्वर्णोद्विग्न मामनाग सुखेषु विगतस्पृहक वीतराग भयक्रोधक स्थित धीर्मुनिरुच्यते यः सर्वत्र नभिस्नेनक तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न त्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संकरते चायं कूर्मोऽङ्गानीव सर्वसः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराकारस्य देहिनः रजवर्षं रजोऽप्यस्य परं दृष्ट्वा निवर्तते यततोऽप्यपि कौन्तेय पुरुषस्विवश्चितः इन्द्रियाणि प्रमादीनि अरिन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वसेहि सय्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगते सुभजायते संगात् संजायते कामः कामक्रोधोऽभिजायते
क्रोधात्म भवति सम्मोहः सम्मोहः स्मृति विभ्रमः स्मृति स्मृति भ्रंसात् बुद्धिनाशक बुद्धिनाशात् प्रणश्यते राधद्वेष विष वियुक्तैस्तु विषयानिन्द्रियैः शरन् आत्मवश्यै विदो यात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां चानिरस्योपजायते प्रसन्नचेतसो ख्यासु प्रियवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत् शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि सरदां यन्मनोनु विधीयते तदहरति प्रज्ञां वायुर्नावमिवाम्पसे तस्मात् यस्य महाभागो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आभूर्यमानमचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामी विहाय कामान्यस् सर्वान् पुमां सरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्राह्मी स्थिति पार्थ नैनां पार्थ विमुच्यते स्थित्वा स्याम मन्तकालेऽपि ब्रह्मनिर्वाण मृच्छते ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्य योगो नाम द्वितीयोऽध्यायः। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि ते चेत्कर्मणस्ते मता भूति जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामेश्रेण वाक्येन बुद्धिं मोहय जीव मे तदेकौ वद निश्चित्य येन श्रेयोगमाप्नुयाम्। श्री भगवानुवाच श्लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्तमया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणा मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न संन्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि तिष्ठत्य कर्म कृते कार्यते कियवसः कर्म सर्व प्रकृति सैगुणैः कर्मेन्द्रियाणि संयम्य या आस्ते मनसा स्मरन् इन्द्रियार्थानि विमूढात्मा मिथ्याचारः स उच्यते। यत्र विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रिये कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं
कर्मज्या योग्य कर्मणः सरि शरीर यात्रा विचन्ते न प्रसिद्ध सिद्धयेद कर्मणः यज्ञात् कर्मणोन् यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सग यज्ञ प्रजास सृष्ट्वा पुरोवास प्रजापतिः अनेन प्रसविष्यन् विष्यत्वं येषाशो येषावो विष्टकामदुःख देवान् भावयतानेन देव ते देवा भवान् यन्तु वक परस्परं भावयन्तः श्रेयः परमवाप्स्यथा इष्टान् भोगान् कि वो देवक दास्यन्ने यज्ञ भाविताक तैतत्तान प्रदायेभ्यः यो भुङ्क्ते स्तेन एव सः यज्ञाशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषये भुञ्जते ते त्वघं पापक यो ये पसन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यतन्न संभवक यज्ञात् भवति पर्जन्यक यज्ञः कर्म समुद्भवं पवक कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वकथं ब्रह्म नित्यै यज्ञे प्रतिष्ठितम् एवं प्रवृत्तिं च सक्रं नानुवर्तयतीक अघायुरुत्रियारमक मोघं पार्थ स जीवति यत्त्वात् मरतिरेव स्यात् यावक आत्मतृप्तस्तमानवक आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते नार्थक न कृतेने तेनेक कश्चन कश्चन नाशास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तोऽभ्यसरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिताम जनकादयक लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदा सरति श्रेष्ठः तत्तदेवेतरो जनक चयत् प्रमाणं कुरुते लोकस्तदनुवर्तते तमे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदिह्यगण्णवर्तेयं चाद् कर्मण्यतन्त्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वसः उत्सीते युरिमे लोकाः न कुर्यां कर्मसेतकम् संगरस्य च कर्तास्यम् उपहन्यामि मा प्रचाक सक्ता कर्मण्य विद्वांसः यदा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तः स्थिकेषु लोक संकरकम् न बुद्धिभेदञ्जन ना बुद्धिभेदञ्जनयेत् अज्ञानां कर्मसङ्गिनां शोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि
गुणकर्माणि सर्वसक अहंकार विमुढात्मा कर्ताकमिति मन्यते तत्त्ववित्तु महाभागो गुणकर्म विभागयोगो गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ये गुणकर्मसु तान कृष्णविनो मन्तान् कृष्णविन्न विशालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निरासे निर्ममो भूत्वा युध्यस्व विगतस् तज्वरक ये मे मनित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यते तेभिः कर्मभिः ये तभ्यसूयन्तः ज्ञानोतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तान् विद्धि नष्टान् न चेतसः शत्रु सञ्जेष्टते प्रकृते ज्ञानवानपि प्रकृति यान्ति भूतानि निगृह किं कर्ष्यति इन्द्रियस्येन्द्रियस्यार्थे रागत्वे सौव्यवस्थितौ तयो न वशमागच्छेत् चेत् तौक्ययस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मास् मनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुनोवाच अदकेन प्रयुक्तोऽयं पापं सरति पुरुषः अनिच्छन्नपि वार्ष्णेय फलादिव नियोजितः श्री भगवानुवाच काम एष क्रोध एषः राजगुणो समुद्भवः मगास्तनो मगापाप्मा विद्येन मिग वैरिणं धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्पेनावृतो कर्पः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन नान्निनो निघ्नवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठान् मुच्यते एतैर्विमोहयत्येषः ज्ञानामावृत्य देहिनं तस्मात् त्वमिन्द्रियाणि यातौ नियम्य भरतर्षभ पाप्मानं प्रशिक्ष्य येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्यागुः इन्द्रियेभ्यः परन्मनः मनसस्तु परबुद्धिः यो बुद्धे परतस्तः एवं बुद्धे परं भूत्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाभागो कामरूपं दुरासदम् ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। ओं श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानकर्म संन्यासयोगः। श्री भगवानुवाच
इमं विवस्वते योगं प्रोक्तवान् समव्ययं विवस्वान् मनवे प्राग मनुरिक्ष्वाकवे ब्रवीत् एवं परं प्राप्तम् इमं राजर्षयो विदुः सकालेनेकमगत योगो नष्ट परन्दप स एवायं मया तेत्य योग प्रोक्त पुरातनक भक्तोऽसि मे सकासेति रहस्यं केतदुत्तमम् अर्जुन उवाच अपरं भवनो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् त्वमादौ प्रोक्तवान् वानिति श्री भगवानुवाच बहुनि मे वियतीतानि जन्मानि तव चार्जुन तान्यहौ वेद सर्वाणि न त्वौ वेत्त परन्तप अजोऽपि सत्नौ ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवायात्मा मायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यं ये वै यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैनिमामे निजोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः भगवो ज्ञानतपसा भूता मद्भव भावमागधाः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ते इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्म च साधुवर्ण्यं मया सृष्टं गुणकर्म विभागशः दस्य कर्तारमभिमां वेद्या कर्तारमव्ययं नामां कर्माणि लिम्बन्ति न मे कर्म फले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि बुभुक्षुभिः गुरुकर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षयसे शुभात् कर्मणोऽप्यपि भोक्तव्यं च विकर्मणः अकर्मणश्च मनश्च भोक्तव्यं गगना कर्मणो गदिगे कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्ण कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्प वर्जिताः निदग्ध कर्माणां तमासुं खण्डितं भूताः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यपि प्रवृत्योऽपि नैव किञ्चित् करोति सः निराशीर्यता सिद्धात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यत्रुच्छालभसन्तुष्टः विद्वन्द्वातितो विमसरः समसिद्धावसिद्धौ च कृतवापि न निबध्यते
गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरदत्कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्मग्नौ ब्रह्मणाकृतं ब्रह्म तेने कन्दव्यं ब्रह्म कर्म समाधिना तैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञाप परे यज्ञं नैवोपशुद्धते श्रोत्रादीतीन्द्रियाण्यन्ये संयमाग्निषु शुद्धते सप्तादीन् विषयानन्ये इन्द्रियाग्निषु शुद्धते सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति नानाधीपिते द्रव्ययज्ञास्तपो यज्ञाः यो यज्ञास्तथा परे स्वाध्यायज्ञाश्च यदयः सम्भसित् विरताग अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानकति हृद्वा प्राणायामपरायणाः अपरे नियताकाराः प्राणान् प्राणेषु जुह्वति सर्वेभ्येते यज्ञविदः यज्ञक्षविदकल्मषाः यज्ञाशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायल्लोकोऽस्त्य यज्ञस्य रुदोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञः विदधा ब्रह्मणो मुखे कर्म जन्मवित् तान् सर्वान् एवं ज्ञात्वा विमोक्षयसे श्रेयान् रव्यमयात् यज्ञात् ज्ञानायज्ञः परन्तप सर्वं कर्मातिखिलं पार्थ नाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं नानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहं ये वै यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो मयि अभिसेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यदैतांसि समित्योग्निः भस्मासात्कुरुतोऽर्जुन नानाग्निः सर्वकर्माणि भस्मासात् कुरु तथा न हि ज्ञानेन सत्पुरुषं पवित्रमिह विद्यते तस्मै योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानल्लो लब्ध्वा परां शान्तिम् असिरेणाधिगच्छति अग्नशास्त्ररद्धदानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगसंन्यस्तकर्माणं सञ्छिन्न संशयम् आत्मबन्धन्न कर्माणि निवर्तन्ते धनञ्जय तस्मादाज्ञान सम्भूतं
ज्ञानासीनात्मनः सिद्वैनं संशयै योगम् आतिष्ठोतिष्ठ भारत। ओम दशदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम सदुद्योऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संशसे यच्छ्रेव येत्योरेकं तन्मे ब्रूहि सुनिश्चितं। श्री भगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्स नित्य सन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाभागो सुखं बन्धात् प्रमुच्यते। सांख्य योगो पृथक् बालाः प्रवतन्ते पण्डिताः येगम् अभ्यास्थितः सम्यक् उभयोर्विन्दति फलम्। यस्साङ्ख्ये प्राप्यते स्थानं तद्योगैरभिगम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाभागो दुःखमाप्तुमयोगतः। योगयुक्तो मुनिर्ब्रह्म न शिरनाधिगच्छति। योगायुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत सत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलयन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन मत्मपत्रमिवाम्पसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मसु शुद्धये। युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिके। अयुक्तः कर्मकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वसि। नवत्वारे पुरे देहे नैव कुर्वन्न कार्यं न कर्तृत्वन्न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफल संयोगं स्वभावस्तु वर्तते न दीर्घे कस्य सिद्भावं न चैव सुकृतौ विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ते जन्तवः। ज्ञानेन तु तज्ज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं। तद्बुद्धयस्तथात्मानः तन्निष्ठास्तत्परायणाः निश्चन्य पुनरावृत्तिं ज्ञाननिर्धूत कल्मषाः। विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि सुनि चैव स्वभागे च पंडिता समदर्शिनः इहैव दर्शित सर्गः येषां सांख्ये स्थितं मनः निर्दोषं हि समं ब्रह्म। तस्मात् ब्रह्मणि ते स्थिताः न
कृष्येत् प्रियं प्राप्य नोद्विजेत् विचेत् प्राप्य सा प्रियं स्थिरबुद्धिरसम्मूढक ब्रह्मविद् ब्रह्मणि स्थितक बाह्यस्पर्शेष्व सक्तात्मा विन्दयात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षय मस्नुते ये हि स्पर्शजायो भोगाग दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय नदेषु रमते पुतक सकृतिहैव यस्योढुं शरीरविमोचनात् कामक्रोधोद्भवं वेगं सयुक्तः सुखी नरक सुखोऽन्तरामक तथान्तर्ष्ये दर्श्योतिरेव यक स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैता यदात्मानः सर्वभूतहिते ते रताः कामक्रोधवियुक्तानां युधिना यत चेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्भाग्यान् चक्षुषैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासभ्यन्तरचारिणौ यदेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विहितेच्छा भयक्रोधक यस्य सदा मुक्त एव सः भोक्तारयज्ञतपसां सर्वलोकमहेश्वरं कृतं सर्वभूतानां नात्वा मां नात्वा मां शान्ति मृच्छति। ओम दशदिदे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। ओम श्री परमात्मने नमः। हत षष्ठोऽध्यायः आत्मसंयम योगः। श्री भगवानुवाच अनाश्रित कर्म फलं कार्यं कर्म करोति यः स सन्न्यासी स योगी च न निरग्ननिर्नसाक्रियः यं सन्न्यासमिति प्रस्तावुः योगन्तौ विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उत्तरेतात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो नो बन्धुः आत्मैव वरिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनः जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव तथा मानापमानयोगो नानाविघ्ना तृप्तात्मा कूटस्थो विजितेन्द्रियः युक्तिच्युत्ये योगी समलोष्टास्मकाञ्चनः सुखेन मित्रार्युदासीन मध्यस्थत्वेष्य बन्धुषु साधुष्वभिचाभावेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसे स्थितः
एकाकी यद सिद्धात्मा निराशीर परिग्रहः सुषौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिन कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यदसिद्धेन्द्रियक्रियक उपविश्यासने युज्यात् योगमात्मविशुद्धये समङ्काय शिरोग्रीवं धारणचलं स्थिरः सप्रेक्ष्य नासिकाग्रम् परिव्रते स्थितः यनस् संयममच्चित्तः युक्त आसीदमत्परः युक्तन्नेवं सदात्मानं योगी नियतमानसः शान्तिर्निर्वाण परमां सत् मत्संस्थामधिगच्छति नाद्यस्नतस्तु योगेस्ते न चैकान्तमनस्नतः न चादि स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताकाराविकारस्य युक्तश्रेष्ठस्य कर्मसु युक्तस्वप्नावयो बोधस्य योगो भवति दुःखः यथा दुःखः यथा विनियतं चित्तम् आत्मन्येव वतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तथा यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यदसिद्धस्य युञ्जतो योगमात्मनः यत्रो परमत्वे सिद्धं तीर्थयोगसेवया यत्र सैवात्मनात्मानं पश्यन्नात्मनि तुष्यते सुखमात्यन्तिकै यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः लभत्वा सावरल्लाभं मन्यते नाधिगन्ततः यस्मिन् स्थितितो न दुःखेन गुरुणाभिविशाल्यते तौविध्याद्दुःख संयोगविशोकैयोगसञ्चितं सनिशयेन योक्तव्यः योगो निर्विन्नसेत्तसा सङ्कल्पप्रभवात् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपवेत् बोध्यादिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निस्सरति मनसञ्चलसस्थिरं ततस्ततो निययेत् आत्मन्येव वसन्नयेत् प्रशान्तमनसं ह्येयनं योगिनं सुखमुत्तमम् उभयते शान्तरजसं ब्रह्मभूतमकल्मषं युक्तन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शं अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि सात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं समयि पश्यति तस्याहं प्रणश्यामि ससमेन प्रणश्यति सर्वभूतस्थितै योगं यो मां
भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपं वेपं येन सर्वत्र समं पश्यति यो योगै योगस्व प्रोक्तः साम्येन मनुष्यूतनक एतस्या गणनक पश्यामि सञ्जलत्वा स्थितिं स्थिरां सञ्जलं किमन कृष्ण असंशयं महाभागो मनोधुर्निग्रहञ्चलम् अभ्यासेन तु कौन्तेय वैराग्येन च क्रियते अचैयदात्मना योगः दुष्प्रापा इति मे मतिः वस्यात्मना तु यथा शक्यो वाप्तुमुपायतः अर्जुन उवाच अयते श्रद्धयोपेतः योगाचलितमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नाभ्रम नश्यति अप्रतिष्ठा महाभागो विमुढो ब्रह्म पति एतन्मे संशयं कृष्ण सेतुमर्कस्य शेषतः त्वधन्यः संशयस्यास्य सेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेगनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत्स्कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वती समाः सुशिनां श्रीमतां के योगभ्रष्टोऽपि जायते अथवा योगिनामेव कुले भवति धीमताम् एतन्ते दुर्लभा भतरं लोके जन्म यदीदृशम् तत् पूर्वाभ्यासेन तेनैव क्रियते कियवशोऽपि सः जिज्ञासुरपि योगस्य सप्त ब्रह्मादिवर्तते प्रियत्नात् प्रयतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधि को योगी नानिभ्योऽपि मदोऽधिकः कर्मिभ्यस्ताधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मत्कथेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ दशदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। नमस्कारम्।